नमो नमः सर्वेभ्यः। अहमस्मि कुमार आदर्शः। भवतां च भवतीनाम् अद्य दिवसस्य संलापशालायां हार्दिकं स्वागतं, हार्दिकम् अभिनन्दनं च करोमि। तथा वयं सर्वे जानीमः यत् अधुना अस्माकं भारतवर्षे चैत्रनवरात्रपर्वः चलायमानम् अस्ति। अद्य नवरात्रपर्वणः पञ्चमदिवसः अस्ति। वयं पञ्चमदिवसे मातुः दुर्गायाः पञ्चरूपस्य अर्थात् मातृ स्कन्दमातुः वयं पूजां कुर्मः, वन्दनां कुर्मः, नमामः, प्रणमामश्च। अतः अद्य अस्माकं विषयः माता स्कन्दमाता एव भविष्यति। निश्चयेन अद्य वयं चर्चां करिष्यामः। किन्तु ततः पूर्वम् अस्माकं यत् ध्येयमन्त्रम् अस्ति तस्य वाचनं करणीयं, यतोहि ध्येयमन्त्रम् एकं शक्तिं ददाति, एकम् ऊर्जां ददाति। अतः ऊर्जां स्वीकृत्य वयं संलापशालायाम् अग्रे प्रारप्स्यामः। अहम् अत्र प्रष्टुम् इच्छामि, कस्यचिदपि इच्छा अस्ति वा ध्येयमन्त्रस्य करणस्य? तर्हि हस्त उच्च कुर्वन्तु, कर्तुं शक्यन्ते, नो चेत् अहं करिष्यामि। अस्तु, तावत् मया एव करणीयमद्य। अहं सर्वान् प्रति निवेदनं करोमि, मूकं भूत्वा एव नेत्रं निमील्यन्तु, करबद्ध्वा मया सह गायन्तु। ओम पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्। जयतु संस्कृतं, जयतु भारतम्। पठत संस्कृतं, वदत संस्कृतम्। धन्यवादः। अधुना वयं प्रारम्भं करिष्यामः। ओम सर्वमंगल्यमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। जयंती मंगला काली भद्रकाली कपालिनी दुर्गे क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। या देवी सर्वभूतेषु माता स्कंद माता रूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। नमस्ते अहं महोदय। चिन्तयामि नमस्ते। नमस्कारः नमस्कारः। अहं किं चिन्तयामि, अधुना तु मम अहम् अहं व्रती अस्मि नवदिवसस्य कृते। तो यावत् पर्यन्तं नवदिनं गच्छति तावत् पर्यन्तं वयम् एकम् ऊर्जाम् अनुभवं कर्तुं शक्नोमि। अहम् एकस्य नूतन प्रकारस्य ऊर्जाम् अनुभवं करोमि और पञ्चदिवसः जातः कदाचित् अपि अनुभवः न जातः। तो निश्चयेन अहं चिन्तयामि नवरात्रिपर्वः अस्माकं कृते ऊर्जाप्रदायी पर्वः अस्ति। अद्य वयं सर्वे जानीमः, प्रथमदिवसे माता शैलपुत्री, द्वितीयविषये माता ब्रह्मचारिणी, तृतीयदिवसे माता चन्द्रघण्टा, चतुर्थदिवसे माता कुष्माण्डा च पञ्चमदिवसे अद्य अस्माकं विषयः समागतः अस्ति, प्रदत्तः अस्ति, माता स्कन्दमाता। अद्य वयं माता स्कन्दमातुः विषये वार्तां करिष्यामः। मित्राणि, वयं सर्वे जानीमः स्कन्दमाता इत्युक्ते स्कन्द अर्थात् कार्तिकेयः। अर्थात् या देवी कार्तिकेयस्य कुमारस्य माता अस्ति तस्याः नाम एव स्कन्दमाता वर्तते इति। अद्य वयं चर्चां करिष्यामः मातुः स्वरूपं कीदृशम् अस्ति, मातुः रूपं किमर्थं चर्चितः अस्ति, मातुः काः विशेषताः सन्ति च, का कथा मात्रा सह सम्बन्धाः सन्ति। वयं देवासुर संग्रामस्य विषये वार्तां करिष्यामः। कथं देवासुर संग्राम मध्ये कुमार कार्तिकेयस्य जन्मम् अभवत्, तस्मिन् समये का भूमिका आसीत् मातुः, एतत् सर्वं वयम् अद्य चर्चां करिष्यामः। मित्राणि, प्रारम्भे अहं केवलम् इति वक्तुम् इच्छामि, अहं न जानामि मम वार्तायां कियत् सत्यता अस्ति वा नास्ति, किन्तु अहं कल्पना करोमि माता शैलपुत्री अस्ति, माता ब्रह्मचारिणी अस्ति, द्वौ कुवारी अविवाहिता स्तः।
अविवाहिते स्तः। तत्पश्चात् आगच्छति माता कुष्माण्डा, माता चन्द्रघण्टा। द्वे विवाहिते स्तः, अर्थात् विवाहः जातः। च पञ्चमरूपेण अस्ति माता, माता स्कन्दमाता। तस्याः अङ्के एकः पुत्रः अस्ति, पुत्रस्य नाम कार्तिकेयः अस्ति। तो अहम् अधुना चिन्तनं करोमि, अहं न जानामि वास्तविकम् अस्ति वा नास्ति, यत् मातुः नवरूपाणि ये सन्ति ते किम् तस्मिन् क्रमे एव अस्ति वा, यथा यथा तस्याः यात्रा अग्रे गच्छति स्म। तो अद्य सर्वम् एतस्मिन् विषयं स्वीकृत्य वयं वार्ताम् अद्य करिष्यामः। अनेक अस्माकं जिज्ञासाः अपि सन्ति। नवरात्रिपर्वं कथं मन्यामहे, सम्पूर्ण भारतवर्षे भिन्न भिन्न प्रकारेण वयं नवरात्रं पर्वं मन्यामहे। और अधुना तु विवक्षुगणे सम्पूर्ण भारतात्, सम्पूर्ण विश्वात् जनाः समागताः भवन्ति। अतः वयं तेषाम् अनुभवमपि श्रवणं करिष्यामः, अर्थात् नवरात्रि पर्वणि तेषाम् अनुभवं किमस्ति। अस्तु, अधिक भूमिका न निर्माणं करणीयं, यतोहि यः सञ्चालकः भवति तस्य भूमिका श्रवणे भवति, न तु वदने। अस्तु, अधुना अहम् एकमेकं कृत्य भवन्तम् आह्वयामि। सर्वप्रथमम् अहं निवेदनं करोमि, बाला सुब्रह्मण्यं महोदय कृपया मञ्चे आगच्छतु, स्ववचनेन अस्माकं मार्गदर्शनं कारयन्तु। भवतां मञ्चे स्वागतमस्ति। शुभ संध्या। मातुः विशेष आशीर्वादं प्राप्तुं नवरात्रः पवित्रः इति मन्यते। तस्याः आशीर्वादं याचयितुं सर्वे भक्ताः मातरं नियमितरूपेण पूजयन्ति। 9 दिनानि मातरं पूजां कृत्वा भवतः इच्छाः पूर्णाः भवितुम् अर्हन्ति इति विश्वासः अस्ति। चैत्रनवरात्रे मातुः 9 रूपाणि पूज्यन्ते। नवरात्रे पंचम्यां स्कंदमाता पूज्यते। वस्तुतः स्कंदस्य माता इति कारणतः एतत् पंचम मातृरूपं स्कंदमाता इति नाम्ना प्रसिद्धम् अस्ति। पुराणेषु स्कंदस्य महिमा कार्तिकेयः कुमारः शक्तिधरः च इति उक्तः अस्ति। प्रसवकामैः महिलैः इदं रूपं पूज्यते इति विश्वासः। स्कंदमाता रूपं मनोहरम् अस्ति। तस्याः 4 बाहुः सन्ति। तस्या दक्षिणहस्तः अभयमुद्रा स्थितौ अस्ति। अन्य पुत्रस्कंदस्य शिशुरूपम् अंके धारयितुं प्रयुज्यते। तस्याः शेषौ हस्तौ दर्शितौ पद्मपुष्पधरौ। सा लघुवर्णा अस्ति। सा कमले उपविष्टा दृश्यते। पद्मासनी इत्यपि प्रसिद्धा। तस्याः वाहनं सिंहम्। तस्याः पूजा द्विगुणं धन्यम् अस्ति। यदा भक्ता पूजयति तदा तस्याः अंके पुत्रः स्कंदः अपि पूज्यते। एवं भक्तः स्कंदस्य प्रसादेन सह स्कंदमाता देव्याः प्रसादं भोक्तुं शक्नोति। तस्याः मन्त्रम् अस्ति, सिंहासनगता नित्यं पद्माश्रितकरद्वया शुभदास्तु सदा देवी स्कंदमाता यशस्विनी। या देवी सर्वभूतेषु मां स्कंदमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। धन्यवादः। धन्यवादः आर्य, भवान् अस्माकं मार्गदर्शनं कारितवान्। अतः भवतां कृते अहं धन्यवादः व्याहरामि। निश्चयेन भवान् यथा स्कन्दमातुः विवरणं दत्तवान्, यथा मातुः हस्ते कमलपुष्पौ स्तः च माता पद्मासना अपि वयं वदामः, यतोहि माता पद्म आसने निवासं करोति। मम एका जिज्ञासा अस्ति, भवतां कृते प्रश्नमपि अस्ति। अस्माकं भारतीयसंस्कृतिमध्ये किमर्थं पद्मपुष्पं बहु चर्चितमस्ति? कमल इत्यस्य पुष्पम् अस्माकं भारतीयसंस्कृते का महिमा अस्ति?
कोऽपि कापि जानाति वा? तर्हि हस्त उच्चे कुर्वन्तु। यतोहि भगवान् विष्णोः हस्ते अपि कमलपुष्पमेव दृश्यते। ब्रह्मदेवः अपि कमलपुष्पमेव निवासं करोति। माता सरस्वती अपि कमलपुष्पमेव निवासं करोति। देवी अनेक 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 महिमाः वर्तन्ते। तो भवन्तः जानन्ति वा? आम्, भगिनी किञ्चित् वक्तुमिच्छति? लक्ष्म्याः हस्ते अपि कमल तत्रापि अस्ति, तत्रापि अस्ति। आम्, कमलपुष्पं कान्तिं भावं दर्शयति। धन्यवादः स्वरूप महोदयः, धन्यवादः। अस्तु, अस्य विषये वयम् अग्रे चर्चां करिष्यामः। अस्तु, एतस्यां सम्भाषणशृङ्खलायाम् अग्रे अहं गमिष्यामि। अग्रे गत्वा अहं सङ्गीता महोदयां प्रति निवेदनं करोमि, कृपया मञ्चे आगच्छतु, स्व उद्बोधनं कारयन्तु। महोदया, भवतीनां स्वागतमस्ति। नमो नमः। अहं प्रथमं श्लोकम् उच्चारयामि। ओम देवी स्कंदमाताय नमः। सिंहासनगता नित्यं पद्मांचित करद्वया शुभादास्तु सदा देवी स्कंदमाता यशस्विनी। या देवी सर्वभूतेषु मां स्कंदमाता रूपेण संस्थिता। नमस्तस्यै नमस्तस्यै नमो नमः। as यथा द श्लोकः दर्शयति, स्कंद माता सिंह आसन गता। अर्थम सा तस्याः वाहन सिंह अस्ति, अतः नाम सिंहासन गता नाम ज्ञातः। तस्याः पुत्र स्कंदः अस्ति, अतः स्कंदमाता एव तस्य नाम, तस्याः नाम। स्कंदमाता नवरात्र्याः पंचमं दिने पूजयामः। तस्याः कृपया मूढो अपि ज्ञानी भवितुं शक्नोति। एतस्यां चतुर्भुजा देव्यां स्वाङ्के शिशु स्कंदः उपविशति। सा एक हस्ते पुत्रं धारितवती। द्वयोः हस्तयोः कमलपुष्पं कमलपुष्पे गृहीतवती। तथा चतुर्थ हस्त वरद मुद्रायां भवति। ये भक्ताः तां पूज्यन्ते तेषां स्कन्दस्य दुर्गामाताय च द्वयोः अनुग्रहौ लभन्ते। ये मुमुक्षवः भक्ताः सर्वेन्द्रियाणां संयम्य स्कन्दमातारं पूजयन्ते तेषां मोक्षं सुलभं भवति इति। मम दोषं कृपया वदतु। महोदया, संस्कृत संभाषणे अधुना दोषं न। वयं सर्वे संस्कृतम् उक्तवन्तः, किन्तु तथापि भवती पृच्छति तर्हि माताय, भवती उक्तवती न माताय कुत्रचित् अपि अहं श्रुतवान्, तर्हि मातुः वा एवमेव भवितुं शक्यते। मम केवलम् इत्येव निवेदनं भवति। मातु, अहं विस्मृतवती। मातु ये अपि वा यः अपि अत्र समागताः सन्ति, सर्वान् प्रति एकमेव निवेदनम्। अधुना सम्भाषणं करणीयम्, अधुना संस्कृतं वदनीयं। कथं दैनिक जीवने अपि संस्कृत भाषा आगच्छेत्, एतस्माकं प्रयोजनम् अस्ति। प्रारम्भिक समये दोषाः भवन्ति, किन्तु दोषानां चिन्तनं कृत्वा विना एव सम्भाषणस्य प्रयासं करणीयम्। अयि वदन्तु भवन्तः, अधुना तु हिन्दी वयं वदामः, किं वयं हिन्दी शुद्धं वदामः वा? कर रहा हूं मैं, एवं तु न भवति। सर्वप्रथमं कर्ता आगच्छति, तत्पश्चात् क्रिया आगच्छति।
तो संस्कृत किमर्थं संस्कृत को अलग ट्रीटमेंट ददामः? संस्कृत अपि एका भाषा अस्ति। भाषामाध्यमेन विचाराणाम् आदानं प्रदानं भवति। अतः ता एव मुख्यं प्रयोजनम् अहं मन्ये। महोदया एका बहु सम्यक् वार्ताम् उक्तवती अत्र अस्मिन् मञ्चे यत् मूर्खः अपि ज्ञानी भवितुं शक्यते मातुः वन्दनात्, मातुः पूजनात्। एतः प्रश्नः मम मनसि बालकालात् अपि आगच्छति, किं केवलं पूजां कृत्वा एव सम्पूर्णं ज्ञातुं शक्यते वा? तर्हि मम पितामहः अहं मम पितामहं प्रति गतवान्। अहं मम पितामहं प्रति अनेक प्रश्नं पृच्छामि, तो अहं तं प्रति गतवान्। तो सः भोजपुरी मध्ये, मम मातृभाषा भोजपुरी अस्ति बिहार क्षेत्रे। सः उदाहरणं कर्तुम् इच्छामि, कोट कर्तुम् इच्छामि, कुछु आपन बल, कुछु देवता के बल। अर्थात अस्माकं पार्श्वे किंचित अस्माकं बलम् अस्ति, पुरुषार्थ अस्ति, अस्माकं परिश्रमम् अस्ति, च किंचित दैव कृपा अस्ति, किंचित मातुः वरदानम् अस्ति। द्वयोः मेलनं भूत्वा एव अस्माकं विकासं भवति। तो वयं परिश्रमं करिष्यामः, किन्तु यावत् पर्यन्तं देवानाम् आशीर्वादं न भविष्यति, अस्माकं मध्ये तु श्लोकः अपि अस्ति, गुरुरेव गति गुरुरेव मति। अर्थात गुरुणाम् आशीर्वचनेन विना, गुरुणाम् आशीर्वादेन विना अस्माकं गति भवितुं न शक्यते। अतः द्वयोः महत्त्वपूर्णता अस्माकं संस्कृतौ विदिता अस्ति। धन्यवादः संगीता महोदया, भवती अस्माकम् उद्बोधनं कारितवती। लिटिल मोर किंचित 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 वक्तुम् इच्छामि। भवता पृष्टवान् यत् कमलस्य पद्मस्य कः विशेषः अस्ति पद्म पुष्पे। पद्मपुष्पस्य विशेषता यह अस्ति, स उद्घाटयति, नहीं, ग्रो करता है। ग्रो करते को क्या बोलते हैं? वर्धते। कमल पुष्पम कीचड़े मलिन सरोवरे अपि वर्धते, परन्तु तस्य पत्रं पुष्पं सरोवरे न लिप्यते। तत्र यदा जल बिंदु, बूंद को क्या बोलेंगे? जलम अस्ति, इट स्लिप्स। जलकणं वक्तुं शक्यते। जलकणं गिर जाता है को क्या बोलेंगे? पतति। हाँ, जल कणम मलिन कणम सर्वे पतन्ति। कमल पद्म पुष्पम सर्वदा स्वच्छ अस्ति इत्युक्ते इन गीतायां पंचम अध्याय से लिप्यतेन सा पापेन पद्म पत्र विमांभसी। पाप में वैसे ही निर्लिप्त होना चाहिए। पापेन वयम वी शुड नॉट, वयम न वी शुड नॉट का क्या लभ्यते, शुड नॉट लप्यत, नहीं मालूम कैसे बोलने का। जैसे पद्म का पत्र होता है वैसे हमको भी पाप में नहीं लिप्त होना चाहिए। यथा वो बता दो आप। भवान वदतु। यथा पद्म यथा पद्मं पङ्के भूत्वा अपि पङ्के भूत्वा पवित्रः भवति, तथैव अस्माकं जीवनम् अपि पवित्रं भवेत्। एवं वक्तुं शक्यते। थोड़ा नहीं आ रहा है, नेक्स्ट टाइम ट्राई कर। प्रयत्नं करिष्यामि। धन्यवाद। संगीता महोदया, भवती तु जीवनस्य सार्थकताम् उक्तवती, जीवनस्य रहस्यम् उक्तवती। अस्माकं वयम् एकस्मिन् वातावरणे निवसामः। यस्य प्रकारस्य अस्माकं वातावरणम् अस्ति तस्य प्रकारस्य अस्माकं विचारः, स्वभावः, संस्कारः, आचारः सर्वं भवितुं शक्यते।
जन्म प्राप्य वयं यस्मिन् समाजे निवसामः तस्य समाजस्य प्रभावः अस्माकम् उपरि भवति एव। किन्तु पद्म अस्य उदाहरणं ददाति कि यदि यदि समाजे सर्वत्र नकारात्मकता अस्ति तथापि भवत्सु सकारात्मकता भवितुं शक्यते। अतः पद्मपत्रात् एतत् अनुभवम् एतत् ज्ञानं वयं गृहीष्यामः इति मे आशा। अस्तु, अग्रे अग्रे गन्तव्यम्। अधुना अस्माभिः सह किरण महोदयः अपि समागतः अस्ति। महोदयं प्रति कारयामि। कृपया मञ्चे आगत्य स्व उद्बोधनं कारयतु। स्वागतमस्ति किरण जी। Mahodaya, can I talk after 2 minutes or 5 minutes? निश्चयेन कापि समस्या नास्ति महोदय। अस्तु, अधुना अस्माभिः यतोहि किरण महोदय कुत्रचित् अपि व्यस्तः अस्ति, अधुना अग्रे गन्तव्यम्। अधुना अस्माभिः सह सायला महोदया अपि विराजमाना अस्ति। महोदयां प्रति अपि अहं निवेदनं करोमि, कृपया आगत्य अस्मान् प्रेरयन्तु स्व उद्बोधनात्। स्वागतमस्ति। नमो नमः महोदय। नमो नमः। अद्य पञ्चमं दिनं स्कन्दमाता कार्तिकेयस्य माता अस्ति। सा कार्तिकेयस्य जननम् अपि मधुकैटपौ अत्यन्तम् अन्यायः कृतवन्तौ। अतः स्कन्द कार्तिकेयस्य जन्मम् अभवत्। शुद्धं वा महोदय? शुद्धं वा? शुद्धं वास्तु। अतः भिन्न केरलराज्ये तमिळ् भाषायां मुरुगन् इति वदामः। कार्तिकेय इति उत्तरभारते स्कन्द इति अपि नाम अस्ति। परन्तु पञ्चमं दिनं बहु मुख्यमपि अस्ति। अधिकं देव्याः वर्णनं अधिकं न जानामि, परन्तु देवी पद्मपत्रमपि मलिनं न भवति। एतत् वक्तुम् इच्छामि। अहं पद्मपत्रस्य उपरि जलं पतति चेत् किमपि न तत्र जलं न तिष्ठति। जलं दूरे गच्छति। वन ड्रॉप किं वदामः अहं न जानामि। पद्मपत्रस्य उपरि जलं या मलिनं किमपि न भवति। पत्रस्य अपि मुख्यम् अस्ति एतत्। धन्यवादः महोदय। धन्यवादः, बहवः धन्यवादः। अभिनन्दनं भवतीनां। यथा भवती उक्तवती यत् कदापि पत्रम् अनमिल्यं न भवति। मम मनसि एका कथा अहं स्मृतवान् अधुना। षड्कक्षायां वा सप्तकक्षायाम् एका कथा आसीत् अस्माकं पुस्तके। तस्यां कथायां जलकणस्य कथा आसीत् कि जलकणः तु समानमस्ति। आकाशतः आगच्छति जलकणः। यदि जलकणः अग्निमध्ये गच्छति
वा एकः कोऽपि पेन् अस्ति न, पेन् हाट् पेन् अस्ति अस्माकं पार्श्वे, आम् अस्माभिः, तर्हि तस्य नष्टं भवति। यदि यदि सः जलकणः यदि यदि गच्छति समुद्रे, तर्हि तु तस्य स्वादमपि मलिनं भवति, यतोहि साल्टी वाटर् भवति समुद्रमध्ये। आम् तत्पश्चात् यदि तत् जलं गच्छति पद्मपत्रे, तर्हि मुक्ता इव दृश्यते, मोती की तरह प्रतीयते कि मोती अस्ति, यतोहि आम् आम् अटैच्मेण्ट् न भवति पत्रेण सह जलकणस्य च। यदि जलकणं सीप् मध्ये गच्छति, मौखिकम् मौखिकम् इति वक्तव्यं वा? हाँ, मौखिकम् हाँ, आम् आम् धन्यवादः। मौक्तिकम्, आम्। और यदि यदि तत् जलकणं गच्छति सीप् मध्ये, तर्हि साक्षात् मुक्ता एव भवति। तो जनः तु एकः एव अस्ति, किन्तु भिन्न भिन्न सत्सङ्गति, भिन्न भिन्न सङ्गति मध्ये गत्वा तस्य भिन्न भिन्न व्यवहारं भवितुं शक्यते। अतः सत्सङ्गति करणीया इति अपि वयम् अत्र ज्ञातवन्तः। सायला महोदय बहु सम्यक् उक्तवती। धन्यवादः व्याहरामि महोदयां प्रति अहम्। और भगवद्गीतायाः श्लोकः तु बहु रमणीयः आसीत्। मम पार्श्वे भगवद्गीता साक्षात् अत्र एव अस्ति। अहं तत् श्लोकमपि दर्शयामि, तस्य विषये पठिष्यामि अपि। धन्यवादः महोदय। महोदय, एकवारं पुनः श्लोकं वक्तुं शक्यते वा भवती? अध्याय जानाति पद्मपत्रविशालाक्ष एतत् वा? आम्, लिप्यते न पापेन पद्मपत्रेण, किञ्चित् एवम् आसीत्। श्लोक लिप्यते न स पापेन पद्मपत्र मीमांभसा। आम् धन्यवादः। धन्यवादः। तं गच्छध्वं तं वदध्वम्, एषा अस्माकं संस्कृति अस्ति कि एक दूसरे की सहायता कर करके अग्रे गन्तव्यम्। तो अस्यां प्रयोगशालायामपि वयम् एवमेव करिष्यामः। भवतोः कृते धन्यवादः। अस्तु, अग्रे चलनीया। अधुना अहं पश्यामि अस्माभिः सह रुबीना महोदया अपि अस्ति। नमो नमः महोदया। महोदय नमो नमः। किञ्चित् वक्तुम् इच्छति वा? अद्य वयं मातुः विषये वार्तां कुर्मः। भवती किञ्चित् इच्छा अस्ति तर्हि वदतु अस्माभिः सह। आं महोदय, किन्तु मम संस्कृतम् अधिकं समीचीनं नास्ति, मम अपि नास्ति, तर्हि मम अहं अपि नास्ति। प्रयासं करोमि। आम् आम्, प्रयासमेव करणीयम्। अस्तु महोदय। पञ्चमं स्कन्दमातेति अहम् एकं श्लोकं पठामि। सिंहासनं गता नित्यं पद्माश्रितकरद्वया शोभादास्त सदा देवी स्कन्दमाता यशस्विनी। अद्य माता दुर्गायाः पञ्चमं दिने स्कन्दमातायाः पूजां भवति। स्कन्द इत्युक्ते माता दुर्गायाः पुत्रमस्ति कुमारकार्तिकेयः। कुमारकार्तिकेयस्य अपरं नाम भगवान् स्कन्द अस्ति। इत्यस्य कारणे माता दुर्गा स्कन्दमातारूपेण अभिहितं भवति। सा दक्षिणहस्ते स्कन्दं धारयति, तथा च नीचैः हस्ते सा पद्मफूलं धारयति। तस्य वाहनं सिंहमहाराजः अस्ति।
सा सर्वाङ्गे शुभ्रभरणा धारयति अ, तथा च सा पद्मफूलस्य उपरि उपविष्टा अस्ति। अत्र अहं एकं स्कन्दमातायाः स्तोत्रं पठामि। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागररम पार पार गहरां शिवप्रभा समुज्ज्वलां स्फुटसागरशेखरां ललाटरत्नभास्करां जगत्प्रेन्तीं भास्करं महेन्द्रकश्यपार्चिता सनत्कुमाररसस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मला भूताम् आतर्क्यरुचिरुबीजां विकारदोषवर्जितां मुमुक्षुभिः विचिन्तिता विशेषतत्त्वमोचितां नानालङ्कारभूषितां मिकेन्द्रबाहुनाग्रजां सुशुद्धतत्त्वतोषणां तीवेन्द्रमारभूषतां सुधार्मिकोपकारिणी सुरेन्द्रकोटिघातिनीं शुभां पुष्पमालिनी सुकर्णकल्पशाखिनीं तमन्धकारयामिनी शिवस्वभावकामिनी सहस्रसूर्यराजिका धनञ्जययोगकारिकां सुशुद्धकालकन्दला सुभटवृन्दमज्ज्वलां प्रजायिनी प्रजापति नमामि मातरं सतीम् स्वकर्मकारिणी गतिहरिप्रया च पार्वतीम् अनन्तशक्ति कान्दितां यशोऽर्थभुक्तिमुक्तिदां पुनः पुनः जगद्गीतां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। धन्यवादः महोदय। अति उत्तमम्। भवती तु अपमानं करोति अस्माकं। भवती कथयति कि अहं संस्कृतं न जानामि। अयि भो किमर्थं भो? एतावत् सम्यक् उक्तवती भवती। बहु सम्यक्। भवान् समीचीनं जानाति। मधुर श्लोकम किञ्चित् जानामि। बहु उत्तमं, बहु उत्तमं। धन्यवादः रवीना महोदय, स्वागतं स्वागतं। रवीना महोदयायाः वार्तातः अहं द्वौ वार्तां स्वीकृत्य किञ्चित् वक्तुम् इच्छामि। महोदया एकां वार्तां कृतवती। अहं पुनः यः सञ्चालकः भवति न, तस्य एकं धर्मः अस्ति, पुनरावृत्तिः न कुर्यात्। ये अपि वक्तारः यदपि उक्तवन्तः तस्य पुनरावृत्तिः किमर्थम्? अतः ये अपि मम भावाः सन्ति महोदयां श्रुत्वा अहम् अत्र वदिष्यामि। महोदया उक्तवती कि स्कन्द कारणात् एव मातुः नाम स्कन्दमाता अस्ति। बालासुब्रह्मण्यम् आर्यः अपि उक्तवन्तः कि स्कन्दमातुः एव स्कन्दमाता इति। महोदय सर्वान् प्रति वक्तुम् इच्छामि। वयं सर्वे जानीमः, अहं तु अधुना छात्रः अस्मि, तु मम संज्ञा किम् अस्ति? अस्य जनस्य एषः पुत्रः अस्ति, किन्तु दशरथ कियत् सौभाग्यशाली पिता अस्ति। बहु न्यूनाः जनाः सन्ति ये दशरथं जानन्ति, किन्तु सम्पूर्ण विश्वे सर्वे जनाः रामं जानन्ति। च राम कारणात् एव दशरथस्य परिचयं भवति। अर्थात् पुत्र कर्म कारणात्, पुत्र परिश्रम कारणात्, पुत्र संस्कार कारणात् एव पितुः सम्मानं भवति। तो एतदेव सौभाग्यम् अस्ति। एतत् वदिष्यामि, पराकाष्ठा अस्ति कि वयम् एतादृशं कार्यं करिष्यामः यथा मम मातुः, मम पितुः ज्ञानं, मम पितुः परिचयं मम नामेन भविष्यति, मम नाम्ना भविष्यति। तो स्कंदः कुमार कार्तिकेयः परम शक्तिशाली, परम ज्ञानी, शास्त्र विद्यासु निपुणः च देवतानां सेनापति आसीत्। तो तस्मात् कीर्तिकारणात् एव माता अपि प्रचलिता अस्ति। तो एषा तु मातुः सौभाग्यम्
वर्तते। द्वितीया वार्ता अत्र अभवत् मुमुक्षु। मुमुक्षु अर्थात् किम्? मुमुक्षु अर्थात् ये मोक्षम् इच्छन्ति, येषाम् इच्छा अस्ति कि अहं मोक्षं प्राप्तुं करिष्यामि। अस्माकं गणस्य नाम किम् अस्ति? विवक्षुगणः। कोऽपि जानाति वा विवक्षु इत्यस्य अर्थं किम् अस्ति? विवक्षु इत्यस्य अर्थं किम् अस्ति? वक्तुमिच्छामि ये वक्तुमिच्छामि वक्तुमिच्छति। इच्छा वक्तुम् इच्छा विवरणं किं किं कर्तुम् वक्तुम् इच्छा। इच्छन्ति? इच्छामः इच्छामः किं संस्कृतं ये वक्तुम् किम् इच्छामः? किं? जयतु वक्तुम्। जयतु स्वरूपः। निश्चयेन विवक्षु अर्थात् ये वक्तुम् इच्छन्ति। तर्हि प्रश्नम् आगच्छति किं वक्तुम् इच्छन्ति? तो संस्कृतं वक्तुम् इच्छन्ति। अतः वयं सर्वे विवक्षवः सन्ति। आम्, संगीता महोदय किञ्चित् वक्तुम् इच्छति। सेम् अस्तु, अग्रे चलनीयम्। एका कथा बहु प्रचलिता अस्ति, पुराणेषु अपि वर्णिता अस्ति। एकदा किमभवत्, एकः असुरः आसीत्। तस्य असुरस्य कोऽपि अन्यः अस्ति, तस्य असुरस्य, किन्तु एषा कथा अहम् अनन्तरं श्रावयिष्यामि। अधुना अनेक वक्ताः अधुना यथा एकमपि दोषम् अहमत्र इङ्गितं कर्तुम् इच्छामि। मातायाः न भवति, मातुः भवति। मातुः, यतोहि माता मातृशब्दः अस्ति, ऋकारान्त शब्दः। तत्पश्चात् वक्ताः न भवति। वक्ता वक्तारौ वक्तारः, वक्त्री इति शब्दः अस्ति। वक्त्री ऋकारान्त शब्दः अस्ति, तस्य रूपं चलति वक्ता वक्तारौ वक्तारः। तो एतत् शोधनीयम् स्व उद्बोधनेषु। यतोहि अस्माकं कर्तव्यम् अस्ति कि दोषं तु करिष्यामः, किन्तु ज्ञानं प्राप्य दोषानां संशोधनमपि करिष्यामः। अस्तु, अग्रिम श्रृङ्खलायाम् अस्माभिः सह स्वरूप महोदयः अपि विराजमानः अस्ति। महोदयं प्रति विनिवेदयामि, कृपया आगत्य स्व उद्बोधनं कारयन्तु। स्वरूप महोदय, भवतां स्वागतम् अस्ति मञ्चे। नमो नमः। श्रूयते वा? आम् आम्। अस्तु, अहं महाराष्ट्रराज्ये वसामि। स्कन्दमातायाः विषये अहं बहुतः न जानामि, किन्तु देव्याः एकं रूपम् अस्ति, तथा च सन्तान इच्छायाः पूर्ति करोति इति सा अस्ति इति अहं जानामि। अत्र महाराष्ट्रराज्ये नवरात्रि तथा भवति, किन्तु नवरात्रे केवलं दुर्गारूपेण पूजनं भवति। तथा अहं बहु न जानामि स्कन्दमाता विषये। तो भवतः अनुभवं किमस्ति नवरात्रि मध्ये? एतद् वदतु कृपया किञ्चित्। अत्र चैत्र नवरात्रि न भवति, अनन्तरं नवरात्रि यत् आगच्छति तदा अहं तत्र गच्छति। नवरात्रायाः दिने बहवः जनाः देव्याः पूजयन्ति, तथा च दाण्डिया नृत्यं करोति। इति दाण्डिया नृत्यं महाराष्ट्रराज्यस्य पारम्परिकनृत्यं नास्ति, इति एडॉप्टेड नृत्य अस्ति गुजरातराज्यस्य, किन्तु बहवः जनाः सम्मिलिताः भवन्ति तत्र। अस्तु अस्तु, धन्यवादः स्वरूप महोदय, भवान् कृतवान्। निश्चयेन अहं चिन्तयामि दाण्डिया गुजरात प्रदेशस्य अस्ति, यपं प्रदेशस्य अस्ति, न भवेत्। देशस्य सर्वाणि नृत्यानि भारतस्य नृत्यानि सन्ति। देशस्य सर्वाः नद्यः भारतस्य नद्यः सन्ति। देशस्य सर्वाणि भोजनपदार्थानि भारतस्य भोजनपदार्थानि सन्ति। वयं भारतीयाः इति मम विचारमस्ति। धन्यवादः महोदय। अधुना अहं चिन्तयामि किरण महोदयः सज्जः अस्ति, अतः पुनरेकवारं महोदयं प्रति आह्वानं करोमि, कृपया आगत्य स्वोद्बोधनं कारयतु।
महोदय अहम् एव अपि व्यस्तम् अस्ति। अहं किञ्चित् समयपश्चात् अहं वक्तुं शक्नोमि। निश्चयेन निश्चयेन कापि वार्ता नास्ति, कापि वार्ता नास्ति। अस्तु, अग्रे गन्तव्यम्। अस्माभिः सह समागतः अस्ति देवाशीषः। नमो नमः, नमस्कारः। नमो नमः, नमः संस्कृताय। अद्य नमः संस्कृताय। कृपया वदतु भवान्। नवदुर्गारूपेषु अद्य पञ्चमं रूपम् अस्ति। अहं सर्वेषां जानीमः, वयं सर्वेषां जानीमः स्कन्दमाता। स्कन्दात् इत्युक्ते कार्तिकेयस्य वैकल्पिकनामतः वैकल्पितनाम इति। स्कन्द इत्युक्ते केवलं श्रेयजातः कार्तिक उपरि। तर्हि माता अर्थात् मातुः भवति, यः स्नेहवत्सला भवति। नवदुर्गाणाम् एकः इति नाम्नाहां स्कन्दमाताम् इति विशेषतः भवति। स्कन्दमाताः प्रायतः सर्वेषां भारतीयं जनानाम् इति नवरात्रं पूजयां कुर्मः। तर्हि स्कन्दमातास्य प्रतीकः भवति। स्कन्दमाताः चतुर्भुजाः भवति। त्रिनेत्रः सिंहारूढः, तस्य एकः हस्ते भयनिर्वर्तक अभयमुद्राः स्थितौ अस्ति। अपरं हस्ते तु तस्य पुत्रस्य स्कन्दस्य अङ्के धारयतु प्रपूज्यते। तस्य सोऽसौ हस्तौ सामान्यतः कमलपुष्पं धारिण्यौ दर्शितौ स्तः। सा लघुवर्णाः यथा सा प्रायः कमले उपविष्टाम् अहं चित्रमध्ये दृष्टवती। तथैव सा कदाचित् तथा सः सर्वदा पद्मासनेपि उपविशति। सः महत्त्वं किं भवति? महत्त्वं भवति सा भक्तानां मोक्ष्य शक्ति समृद्धि निधि च परस्कृत्य ददाति इति विश्वासः अस्ति। सा निरक्षरस्यपि साक्षरं दातुं शक्नोति। यदि सः तां भक्ति सहकारेण पूजयति तर्हि अस्माकं सर्वेषां बद्धता भवति। तस्या पूजा कुर्वन् भक्तस्य इन्द्रियाणां मनसानां निरपेक्षं नियन्त्रणं भवति। लौकिकबन्धनात्मानां पूजयित्यै कनिष्ठायां तस्या पूजां द्विगुणं धन्यम् अस्ति। तस्या पूजा अन्ते मोक्षायाः अनुकूला भवति। सा नियमितरूपेण अग्निदेवी इति नाम्नां प्रसिद्धा अस्ति। तस्य किमपि ध्यानः भवति वा? तस्य ध्यानं सिंहासनं गतां नित्यं पद्माश्रितकरद्वयं शुभादस्तु सदा देवी स्कन्दमातां यशस्विनीं। नमो नमः। किञ्चितं त्रुटिः भवति तर्हि अति उत्तमम्। अति उत्तमः। निश्चयेन बहु सम्यक् भवान् उक्तवान्। निश्चयेन वयं धन्याः स्मः भवतां वचनानां श्रुत्वा। धन्यवादः देवाशीष महोदयः। धन्यवादः भ्राता। आम्, किञ्चित् मेघना भगिनी किञ्चित् वक्तुम् इच्छति। आम्, नमो नमः। सर्वेभ्यः नमो नमः। नवरात्रेः पञ्चमदिने सर्वेभ्यः शुभाशयाः। अहं लघु वाक्यानि वक्तुम् इच्छामि। स्कन्दमाता, स्कन्द याने गोद, पार्वत्याः अन्य नाम स्कन्दमाता। कार्तिकेय स्कंद कई वाक्य हम हिंदी में बोल सकती हो क्या? एक दो वाक्य।
हाँ, मध्ये मध्ये हिन्दी चलेगा। भवितुं शक्यते। हाँ, हाँ। मध्ये मध्ये किञ्चित् किञ्चित् हिन्दी आगच्छेतुं शक्यते, हाँ अवगन्तुं हाँ शक्यते। कार्तिकेय स्कंद गोद पे बैठता है, इसीलिए पार्वती को पार्वत्या अन्य नाम स्कंद माता। कार्तिकेय प्रथमपुत्र शिवपार्वत्य शिवपार्वती सन्ति। कार्तिकेय शस्त्र निपुण युद्ध निपुण आसीत्। अतः स्कंदमाता युद्ध निपुणाय इति तस्याः ख्यातिः अस्ति। एवं मम ज्ञात्वा अस्ति। धन्यवादः। साधु साधु, जयतु जयतु। उत्तमम् उद्बोधनं भवती कारितवती मञ्चे। भवत्याः कृते मम शुभाशयाः, धन्यवादः। अस्तु, अग्रे यदि अहं द्रष्टुं शक्नोमि तर्हि अस्माभिः सह ओम महोदय अपि समागतः। नमो नमः महोदय, भवान् वक्तुम् इच्छति वा स्कन्दमातुः विषये? न वक्तुमिच्छति? कापि वार्ता नास्ति, श्रवणमपि भवेत्। श्रवणं भूत्वा अपि भाषायाः ज्ञानं भवति। अधुना एका वार्ता अस्ति। गर्वः अस्ति न अस्माकं, तो महोदय सद्य जन्मदिवसः अस्ति। अतः तस्मात् कारणात् सः किञ्चित् व्यस्तः अस्ति। अतः अद्य अहं चिन्तयामि तस्य उद्बोधनं भवितुं न शक्यते, किन्तु तथापि सः अत्र युक्तम् अस्ति, यतोहि सः मध्ये आगत्य अस्माकम् उद्बोधनं श्रावयति। अतः गर्वमहोदयं प्रति जन्मदिवसस्य हार्दिकशुभकामनाः अहमपि ददामि, भवन्तः अपि ददतु इति मम इच्छा। अस्तु, अग्रे वयं गर्व तस्मात् पक्षतः अहं धन्यवादः कारयामि सुब्रह्मण्यं महोदय। जन्मदिवसस्य शुभजन्मदिवसः। गर्वमहोदयाः संस्कृतभाषायाः गर्वम् एवमस्ति। जयतु जयतु जयतु। गर्वः संस्कृतस्य गर्वः अस्ति। वाह, उत्तमः वाक्यः। अहम् एकं जन्मदिनमिदम् अहं किञ्चित् अहम् एकं गीतं गातुम् इच्छामि। अहं न जानामि, गीतं न जानामि, परन्तु शब्दं जन्मदिनमिदम् आमाम्। भवती गायतु। न भवती करोतु कृपया। मम सह भवती अपि गायतु। आमाम्। जन्मदिनमिदम् अयि प्रिय सखे, शं ते सर्वदा मुदम्, शं ते सर्वदा मुदम्, प्रार्थयामहे भवशतायुषी, प्रार्थयामहे शतायुषी। ईश्वरः सदा त्वां सदा रक्षतु। आमाम्। ईश्वरः त्वां सदा रक्षतु। पुण्यकर्मणां कीर्तिमर्जयं, जीवनं तव भवतु सार्थकम्, जीवनं तव भवतु सार्थकम्, जीवनं गर्वः भवतु सार्थकम्। जन्मदिनमिदम् अयि प्रिय सखे। बहु सम्यक् जीवनं गर्वः भवतु सार्थकम्। धन्यवादः, बहु सम्यक् उक्तवती। जय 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 जय। गर्वपक्षतः अहं गर्व सर्वेषां महोदय कृते श्रूयते वा? गर्व महोदय इदं नास्ति वा?
अहं चिन्तयामि गर्वः कुत्रचित् व्यस्तः अस्ति, अतः तस्मात् पक्षतः अहं धन्यवादः दास्यामि। एतत् रिकार्डिङ्ग् यूट्यूब् मध्ये अपि गमिष्यति, एतत् रिकार्डिङ्ग् यूट्यूब् मध्ये अपि गमिष्यति, तर्हि तत्र सः श्रोतुं शक्यते। ब- अहम् एतदेव वक्तुमिच्छामि, गर्वमहोदय एवं प्रकारेणेव संस्कृतकार्येषु निमग्नः भवेत्, च च निश्चयेन स दीर्घायुः भवेत्, दीर्घायुः भूत्वा तस्य क्षणं क्षणं कर्पणं भवेत् इति अस्माकं प्रार्थना, देवं प्रति च माताम्बिकां प्रति। महोदय अहं किञ्चित् वदामः धन्यवादः। इच्छुक अस्ति। वदतु। जन्मदिवसे वैदिकपरम्परायाः अष्टचिरञ्जीविनां पूजां भवति। अष्टचिरञ्जीवी अहं सम्पूर्ण अष्टचिरञ्जीवी जीवानाम् अहं नामं वक्तुं न शक्नोमि, किन्तु अहं जानामि व्यासदेव एकचिरञ्जीवी अस्ति, अश्वत्थामा अपि एकचिरञ्जीवी अस्ति, हनुमान् अपि एकचिरञ्जीवी अस्ति, सप्तऋषयः इत्यादि चिरञ्जीवी अस्ति। ते विभिन्न गुण प्रतिनिधि करोति कुर्वन्ति। ते व्यास भगवत् नारायणस्य साहित्य अवतार विस्तृत हेतवः साहित्य अवतारम् अस्ति। तर्हि वयं प्रार्थयति मम जन्मदिवसे अहमपि शास्त्र ज्ञानम् अपि भवति इति वयं प्रार्थयन्ति। हे अश्वत्थामा अपि ब्राह्मणस्य पुत्रः अस्ति। तर्हि अहं ब्राह्मणपुत्रमेव ब्रह्मतेजमपि आप्नोति इति भावेन अश्वत्थामा एव प्रार्थनां करोति। हनुमत भगवद् रामस्य दास अर्थात् भगवद् रामस्य सप्रिय पार्षद अस्ति। तर्हि हनुमतस्य अहं प्रार्थनां करोति, यदा हनुमान् भगवन् रामस्य प्रिय अस्ति, तर्हि अहमपि भगवतः सेवा निमग्नम् आगामी दिने भवितुं शक्नोति इति भावेन अहं प्रार्थनां करोति। तर्हि विभिन्न अष्टचिरञ्जीवी मध्ये जन्मदिवसे वैदिकपरम्परायाः अष्टचिरञ्जीवी पूजानाम् इति भवति, अहम् इति जानामि। तर्हि सर्वे अष्टचिरञ्जीवयः गर्वमहोदय आशीर्वचनं ददाति इति अहं विचारं करोति। अहं गर्वमहोदय, how to say on behalf of him, I pray to Ashtachiranjeevi that they will bless to him. How to say? गर्वपक्षतः अहं प्रार्थयामि। गर्भपक्षतः अहं प्रार्थयामि अष्टचिरञ्जीवी मध्ये। यत ये महोदय अपि अष्टचिरञ्जीविनः सन्ति, ते गर्वस्य कृते आशीर्वाद प्रदायेयुः इति। आं महोदय। भवतः अहं श्रूयते वा? आम् श्रूयते, भवतः वाणी आगच्छति। ध्वनि श्रूयते। धन्यवादः। अहं स्कन्दमाता मातुः सर्च मध्ये, ये अन्तर्जालं मध्ये सम्यक् रूपेण सर्च कर्तुं न शक्नोमि। भावार्थे अहं अद्य किञ्चित् व्यस्तमस्मि, किन्तु अहं प्रयत्नं करोमि, यत्रपि किञ्चित् अहं जानामि तर्हि अहं वक्तुं प्रयत्नं करोमि। स्कन्दमाता, स्कन्द अर्थात् कार्तिकेय, मातुः पुत्रः कार्तिकेय, स्कन्दमाता तस्य माता स्कन्दमाता अस्ति। एकं कथा अस्ति,
हाँ, भगवान् शिव शिव ध्यानं करोति, वयं सर्वे जानीमः, किन्तु समाधिं स्थिता अस्ति। तर्हि एकम् असुरं बहु सर्वे जनानां पीडां ददाति, बहु कौतूहलं करोति, बहु हिंसां करोति। किन्तु ये असुर अस्ति ते भगवतः शिवस्य पुत्र केवलं हत्यां न kill, how to say, how he only the son of Lord Shiva can kill. केवलं भगवतः शिवस्य पुत्र अपि हन्तुं शक्नोति, न किञ्चिदपि न देवता न दानवः न गन्धर्व यक्ष असुरा किञ्चिदपि ते असुरा ते असुरः हन्तुं न शक्नोति। तर्हि सर्वे देवताः एकं योजनां कृतवन्तः। ते योजना कृतवन्तः किं करोति, कामदेवायं गत्वा प्रार्थयन्तः, भो कामदेवः, एकं योजना अस्ति, भगवान् शिव समाधिस्थ अस्ति, किं रूपेण असुरं हन्तुं शक्नुयामः। तर्हि देवा अपि योजनां कृतवान् कि कामदेव, भवान् काम उत्तेजना इत्यादि भवतः कामसङ्कल्प इत्यादि भगवान् शिव मध्ये भवान् योजनां कृत्वा भवान् how to say, you just release your all the arrows of the kama bhavatah, how to say, I just could not translate. ये अपि भवतः पार्श्वे कामशक्तयः उपस्थिताः सन्ति, तेषां प्रयोगं कारयन्तु इति भावानुवादः अहं कृतवान्। धन्यवादः महोदय। तर्हि सर्वे देवा गत्वा कैलासे, कामदेव अपि गत्वा विभिन्न उपायं योजित्वा भगवान् शिवस्य समाधि भङ्गं कर्तुं प्रयत्नं कृतवन्तः। तर्हि भगवान् शिव कामाधीन नास्ति, भगवान् शिव त्रयगुणातीतः अस्ति। भावार्थ इति अस्ति, सः कदापि न कामं लिप्यते, स कामं यदि वशं करोति, I mean he is the master of the senses, सः इन्द्रिय विजय अस्ति, कदापि कामं भगवन् शिवस्य प्रभावं कर्तुं न शक्नोति। तर्हि भगवान् शिव क्रुद्ध जातः कामदेवस्य इति कार्यं दृष्ट्वा। तर्हि भगवान् शिव तिस्रः नेत्रम् उद्घाटयः कामं भस्मं करोत्। तर्हि कामं भस्मं कृत्वा कामदेवस्य पत्नी एरति शिवेन शिवात् how to say, she went near to Lord Shiva. शिव समीपे गत्वा सा शिव समीपे गत्वा प्रार्थयति, भो प्रभु, भवान् महादेव अस्ति, आशुतोष अस्ति, भवान् शीघ्रं प्रसन्नं भवति, अहं मम पतिः नाशं जातः, किं रूपेण अहम् असती भवत्,
अहम् असति भवामः, भवान् कृपां करोतु इति रोदनं करोति सा। तर्हि शिवं भगवान् शिवः आशीर्वचनं ददाति कि भविष्यति भगवान् कृष्णस्य पुत्र जायति प्रद्युम्नः, स एव काम शरीरं प्राप्नोति। कामदेव भगवान् कृष्णस्य पुत्र भवति, तस्य सः प्रद्युम्न नामेन ज्ञायते इति आशीर्वचनं भगवान् शिव ददाति। तर्हि अन्य विषये भगवान् शिव, how to say, after that Lord Shiva wake up from the meditation, I mean the trance, तत्पश्चात् भगवान् शिव योग निद्रातः, no, it's not योग निद्रा, समाधि। योग निद्रा भगवान् विष्णुं समाधि इति मन्ये। तत्पश्चात् भगवान् शिव समाधि उद्घाटित्वा, how to say, he came out of तत्पश्चात् भगवान् शिव समाधि उद्घाटित्वा माता पार्वती सहेन एकं पुत्रं प्राप्नुवन्ति, सः स्कंद नामेन ज्ञायते। तत्पश्चात् स्कंद, मातुः नाम पार्वती, दुर्गा मातुः नाम स्कंद माता इति अभवत्। स्कंद माता इति अभवत्। तर्हि माता स्कंद माता तारकासुर, अहं किञ्चित् विस्मरामि। तारकासुर एकम् असुरम् आसीत्, अहं न जानामि इति। स्कंदेन माता इति स्कंद माता अहं जानामि महोदय, धन्यवाद। अति उत्तमम्। तारकासुर योग्यम् अस्ति आणि कामदेव इति मन्मथ अस्ति। आं माता, धन्यवादः। तारकासुर, कामस्य नाम मन्मथ। समाधि बहिः आगता, शुद्धमस्ति, समाधि से बाहर आया। समाधि बहिः आगता, समाधि, धन्यवाद महोदय। समाधि पंचमी समाधि, समाध्या, हाउ टू से, समाधि बहिः आगता, समाधि समाधे है। हरि का अर्थ होएगा ना, समाधि पंचमी। हरे है अस्ति खलु। अहं चिन्तयामि समाधि स्त्रीलिङ्ग अस्ति, अतः मति अनुसार चलिष्यति। हरि तु पुल्लिङ्ग अस्ति न। समाध्याः बहिः आगतः। हाँ, जयतु जयतु जयतु। हाँ, अस्तु। अहं किरण महोदयस्य कथायां किञ्चित् योजयितुम् इच्छामि। तत्पश्चात् वयं संलापशालायाः अन्तिम क्षणे गमिष्यामः। यथा तारकासुरः एकः राक्षसः आसीत्, असुरः आसीत्, तस्य प्रकोप कारणात् सम्पूर्ण विश्वे त्राहिमाम् आसीत्, कोलाहलः आसीत्, कौतूहलः आसीत्। सः सर्वान् जनान् ताडयति, मारयति। तत्पश्चात् तस्मिन् समये एव, यतोहि सः बहु तपस्यां कारितवान्, तपसम् आचरित्वा सः ब्रह्मदेवं प्रसन्नं कृतवान्। ब्रह्मदेवं प्रति सः अनुरोधं कृतवान्, हे ब्रह्मदेव, मम कृते अमरत्वं ददातु, तत् अहं सर्वदा अमर भवितुम् इच्छामि।
तस्मिन् समये ब्रह्मदेव उक्तवान् कि अयि भो येषामपि जन्म भवति न पृथ्वीलोके तेषां मृत्यु निश्चयेन भवति, अतः अमरत्वं दातुं न शक्नोमि। तर्हि सः उक्तवान् कि तर्हि किं तर्हि सः बहु बुद्धिमान् आसीत्, सः बहु मस्तिष्कस्य प्रयोगं कृतवान्। सः उक्तवान् भवान् एतत् आशीर्वादं ददातु कि मम मृत्यु शिवपुत्रस्य हस्तेन भविष्यति। सः जानाति स्म शिवः तु एकः वैरागी अस्ति, शिवः ब्रह्मचारी अस्ति, कदापि विवाहः न करिष्यति। यदि विवाहः न करिष्यति तर्हि पुत्रः न भविष्यति, अर्थात् अहम् एक प्रकारेण अमर भविष्यामि, अमरत्वं प्राप्स्यामि इति चिन्तयित्वा सः एतत् वरं स्वीकृतवान् ब्रह्मदेवात्। अस्तु, किन्तु वयं सर्वे जानीमः कि कामदेव कारणात् बहु सम्यक्तया सम्पूर्णकथा श्रावितवान् किरण महोदयः। कामदेव कारणात् महोदय समाधितः बहिरागत्य महादेवः पार्वत्या सह विवाहं कृतवान्। तयोः पुत्रः एव स्कन्दः कार्तिकेयः अस्ति। देवासुर संग्राम मध्ये कार्तिकेयः देवानां पक्षतः सेनापतिः अपि आसीत्। सः युद्धमपि कारितवान् और युद्धेषु तारकासुरस्य हत्यां कृतवान्। तो अहं प्रारम्भे एव उक्तवान् कि पुत्रस्य यशकारणात् पितॄणां मातॄणां मातॄणां जय भवति, चर्चा भवति। अतः कार्तिकेयस्य परिश्रम कारणात्, कार्तिकेयस्य शौर्य कारणात् एव शिवस्य प्रशंसा भवति। आम्, कृपया मार्गदर्शनं करोतु। हत्या इति शब्दप्रयोगं समीचीनम् अस्ति वा, तथा च वध इति समीचीनं? कः शब्दः न श्रुतवान् अहं? हत्या इति शब्दः समीचीनम् अस्ति वा? हन्तुं हन्तुं भवति। हन्तुं हित्वा आम्, यतोहि हतो, हन्ति not हत्या। एषः एकः धातुः अस्ति। हत्या तु हिन्द्याम् अभवत् न, हत्या हिन्द्याम् अभवत्। आमां, धन्यवादः। अस्तु, तर्हि सर्वे जनाः अत्र उक्तवन्तः यदि भवतीनां मस्तिष्के कोऽपि प्रश्नः अस्ति वा किञ्चित् वक्तुं कामो सन्ति तर्हि निश्चयेन हस्ते उच्च कुर्वन्तु, नो चेत् वयं समापनं करिष्यामः। अहं चिन्तयामि सर्वे जनाः परिपूर्णाः सन्ति। अस्तु, निष्कर्षे केवलम् इति एव वक्तुम् इच्छामि अहं कि यथा माता स्कन्दमाता मातुः पुत्रः स्कन्दः देवासुरसङ्ग्राम मध्ये देवपक्षतः युद्धं कारयित्वा सम्पूर्ण विश्वे शान्तिस्थापनं कारितवान्, सम्पूर्ण विश्वे कोलाहलात् मुक्तः कृतवान्। तर्हि हे माता, ये अपि अस्माकं मानसिक द्वन्द्वः सन्ति, मानसिक पीडाः वर्तन्ते, अस्माकं मध्ये द्वेषः सन्ति, राग अस्ति, क्रोध अस्ति, तेषामपि मातुः शान्तिं कारयति इति मम मातरं प्रति निवेदनमस्ति। सर्वेषां दिवसः शुभं भूयात् इति मम कामना। अस्तु, अधुना वयं शान्तिपाठं करिष्यामः, तत्पश्चात् विरामं करिष्यामः। सायला महोदय किञ्चित् वक्तुम् इच्छति वा? शान्तिमन्त्रं वदामि वा? निश्चयेन वदतु महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्। धन्यवादः सर्वेभ्यः। बहु सम्यक् आसीत्। धन्यवादः। बहु सम्यक्। धन्यवादः महोदय, धन्यवादः। शुभरात्रिः। सर्वेभ्यः धन्यवादः। वयं पुनर्मिलामः। श्वः अस्माकं षड्दिवसः अस्ति, अतः मातरं स्वीकृत्य वयं वार्तां करिष्यामः। अद्य दिवसे भवन्तः समागताः भूतवन्तः, अतः सर्वेषां कृते हार्दिक धन्यवादः, हार्दिक अभिनन्दनं करोमि अहं। पुनर्मिलामः श्वः। शुभरात्रिः। नमस्कारः।